सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। दुश्चरितात् निवृत्तिः। कश्चन चोरः धनापहरणं लुण्ठनं मारणं च तस्य प्रवृत्तिः। जीवननिर्वाहाय सः अन्यं मार्गं न जानाति, अतः तानि एव कर्माणि कुर्वन् जीवनं यापयति सः। एतादृशं जीवनं निन्द्यम् इत्यपि सः जानाति। जीवने उन्नतिः साधनीया इति इच्छा तस्मिन्नपि अस्ति। अतः एव सः महात्मानम् उपदेशं श्रोतुमपि गच्छति। कदाचित् सः गुरुनानकवर्यस्य उपदेशं श्रोतुं गतवान्। उपदेशावसरे गुरुनानकः असत्यकथनचौर्यादीनां निन्द्यत्वं प्रतिपाद्य एतादृश्यः प्रवृत्तयः परित्यक्तव्याः इति बोधितवान्। सर्वेषां निर्गमनस्य अनन्तरं चोरः नानकवर्यं प्रणम्य स्वपरिचयं श्रावयित्वा मम उन्नत्यै कः मार्गः इति पृष्टवान्। नानकः अवदत्, चौर्यादिकं परित्यज्यताम्, जीवननिर्वाहाय श्रमपूर्वकं कार्यं क्रियताम् इति। ततः निर्गतः चोरः मासानन्तरं प्रत्यागत्य नानकम् अवदत्, श्रीमन्, चौर्यादिकम् अहं त्यक्तुं न शक्नोमि। यदा श्रमाय उद्यतः भवेयं तदा मनः वदति, विनाश्रमं चौर्यादिना धनं प्राप्यते, तदेव क्रियताम् इति। अतः प्रयत्नेन अपि अहं चौर्यादिकं त्यक्तुं न अर्हामि इति। भवतु नाम, चौर्यादिकम् अनुवर्तताम् इति मन्दहासं प्रकटयन् अवदत् नानकः। तेन पापं खलु अर्जितं भवेत्, सातङ्कम् अवदत् चोरः। तच्छ्रुत्वा नानकः अवदत्, तदर्थं परिहारमार्गः अस्ति। तद्दिने भवान् यत् शुभाशुभं कर्म कृतवान् तत्सर्वं सायं जनानां पुरतः वदतु, किन्तु असत्यं तु कदापि न वक्तव्यम् इति। अस्तु इति उक्त्वा अङ्गीकृत्य गतः चोरः पक्षानन्तरं प्रत्यागत्य अवदत्, श्रीमन्, जनानां पुरतः स्वदुश्चरितानां कथनात् लज्जाम् अनुभवन् अहम् इदानीं तानि कार्याणि सर्वथा परित्यक्तवान् इति।